नमो नमः। जीवन शैली कार्यक्रमे भवतां स्वागतम् अभिनन्दनम् अभिवन्दनम्। मित्राणि, अद्य जीवनशैली कार्यक्रमे वयं संस्कृतभाषायाः वैशिष्ट्यम् अर्थात संस्कृत भाषा की विशेषताएं अस्मिन् विषये चर्चां कर्तुम् उपस्थिताः स्मः। अद्य संस्कृत भाषा की विशेषताएं इस विषय पर हमारे साथ चर्चा के लिए जो मेहमान हैं, जो अतिथि हैं, जो विषय विशेषज्ञ हैं, उनका मैं आपसे परिचय करा दूं। हमारे साथ चर्चा करने के लिए यहाँ पर उपस्थित हैं डॉक्टर निरंजन मिश्र जी। आप श्री भगवान दास आदर्श संस्कृत महाविद्यालय हरिद्वार में एसोसिएट प्रोफेसर हैं और साहित्य अकादमी आदि अनेक पुरस्कार आपको मिले हुए हैं और अनेक काव्यों के, महाकाव्यों के आप रचयिता हैं। मित्राणि, वयं जानीमः संस्कृत भाषा देव भाषा, संस्कृत भाषा वेद भाषा, संस्कृत भाषा अमृत भाषा। न केवलं देव भाषा, इयं भारतीयानाम् अस्माकं सर्वेषाम् अपि जीवनशैली एव। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं, संस्कृतस्य सदा भक्तो वन्दे संस्कृत मातरम्। संस्कृत भाषा भारतस्य आत्मा अस्ति। संस्कृत भाषां विना कथमपि भारतस्य कल्पना एव कर्तुं न शक्यते। अद्य इदानीम् अपि अस्माकं यानि शाश्वत मूल्यानि सन्ति, ये उच्च आदर्शाः सन्ति, ते सर्वेपि संस्कृत भाषायाम् एव सन्ति। संस्कृत भाषा भारतस्य प्रतिष्ठायाः कारणम् अपि अस्ति। यथा उच्यते, भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। भारतदेशस्य प्रतिष्ठायाः कारणम् एव संस्कृतम्। अपि च उत्तराखण्ड राज्यस्य द्वितीया राजभाषा अपि संस्कृत भाषा अस्ति। अतः इदानीं संस्कृत भाषा की विशेषताएं किं वा संस्कृत भाषायाः वैशिष्ट्यम् इत्यस्मिन् विषये इयं चर्चा काचित् प्रासंगिकी चर्चा अस्ति। अतः इदानीम् अस्माकं ये विषय विशेषज्ञ रूपेण अत्र उपस्थिताः सन्ति डॉक्टर निरंजन मिश्र महोदयाः, अहं तान् पृच्छामि यत् महोदय, संस्कृत भाषा अस्माकं भारतीयानां जीवनशैलीं प्रभावयति। अस्माकं भारतीयानां जीवनस्य सर्वाण्यपि मूल्यानि संस्कृतभाषायाम् एव सन्ति, यथा मया अत्र इदानीं पूर्वमपि उक्तं। तर्हि कथम् एषा संस्कृतभाषा, कथम् इदं संस्कृतम् अस्माकं सर्वेषां जीवनं प्रभावयति इति? सर्वप्रथमं तु सर्वेभ्यो संस्कृतानुरागिभ्यो मत्पक्षतः सादरं नमो नमः। इदानीं स्वयमेव भवता प्रतिपादितं यत् संस्कृतं विना भारतस्य कल्पना कर्तुं न शक्यते इति वाक्यं यदस्ति तदेव प्रमाणयति यत् भारतीय जीवन शैलीमेव विवृणोति संस्कृत भाषा। सत्यं। यत् संस्कृते लिखितमस्ति शास्त्ररूपेण तदेव अस्माकं जीवनं, यत् अस्माकं जीवनं तदेव अस्माकं ग्रन्थे वर्तते। सत्यं कि जीवनं यदि वर्तते तो जीवनस्य स्यात् किमपि लक्ष्यं, कस्यापि कार्यस्य किमपि लक्ष्यं भवति। तो अस्माकं यत् जीवनं विधिना प्रदत्तमस्ति तस्य किमपि लक्ष्यं स्यात्। अस्माकं लक्ष्यं चत्वारः पुरुषार्थाः सन्ति। धर्मार्थ काम मोक्ष। सर्वत्र पठन्तु भवन्तः। यथा धर्मार्थ काम मोक्षाणां वैचक्षण्यं कलासु च करोति कीर्तिं प्रीतिं च साधु काव्य निसेवनम् इति आचार्याः वदन्ति लक्षणकाराः। धर्मे अर्थे च कामे च मोक्षे च भरतर्षभ यदि हास्ति तदन्यत्र जन्ये हास्ति न तत् क्वचित् इति प्रमाणयति महाभारतम्। सत्यम्। अर्थात एतद् विषये यत् किमपि वर्णितं वा यत् किमपि करणीयं तत् सर्वं
संस्कृत भाषायां सुलभम अस्ति। जीवनं शैली किं नाम जीवन शैली कार्यक्रमः। तो जीवन से शैली का जीवन पद्धति केन प्रकारेण अस्माभिर जीवनं यापयितव्यम् तां पद्धतिं निर्मात्येषा भाषा। तो यदा संस्कृत नामेव अस्ति संस्कृतं तो जीवनं सुसंस्कृतं स्यात् इति तु सामान्याः जनाः अपि जानन्ति कि ये संस्कार विहीनाः भवन्ति तेभ्यो वयं वा ग्रामीणाः वदन्ति अय संस्कार विहीनो जनः वर्तते। सत्यं। तो तेन संस्कार विहीनं जनं न वाञ्छति एतत् प्रमाणितं भवति। तो संस्कारं यदि वाञ्छसि तर्हि संस्कृत भाषायाः आवश्यकता यतो हि संस्कृत भाषा वर्तते। तो भाषा यादृशी भविष्यति तादृशी तस्य जनस्य संस्कारो भविष्यति इति निश्चितं कि यतो हि पश्यन्तु नाम भौगोलिक परिस्थित्या अपि यदि पश्यन्तु तो यत्र यादृशी परिस्थितिः वर्तते भाषा यादृशी वर्तते तादृशे स्थले मानवानां जनानां व्यवहारोऽपि तादृशः एव भवति। देशकालानुरूपं यथा भगवान् श्रीरामः यदा शंकरस्य स्तुतिं करोति तो शब्दं पश्यतु नाम नमामि समीशान निर्वाण रूपं विभुं व्यापकं ब्रह्म वेद स्वरूपं। परंच भगवतः शंकरस्यैव स्तुतिं करोति लंकाधिपतिः रावणः जटाटवी गलज्जल प्रवाह पावितस्थले गलेवलंब्य संबितां भुजंगतुंग मालिकाम् इति इयं भाषा स्वतः एव शब्द माध्यमेनैव प्रमाणयति यत् अयं जनः कीदृशः। सत्यं। तो यदि सुसंस्कृतां भाषां पठामि सुसंस्कृत भाषां जीवने स्वीकरोमि तदा सामान्यतः सुसंस्कृत जीवनं भवति यद् वाञ्छितमस्ति जनानां कृते। अतः जीवन शैली एव संस्कृत भाषा नेतरत्। उत्तमं। संस्कृत भाषा एव जीवन शैली यथा तत्र भवद्भिः प्रतिपादितम् आचार्यः मम्मटः तत्र काव्यप्रकाशे कथयति रामादिवत् प्रवर्तितव्यं न तु रावणादिवत्। इत्युक्ते संस्कृत भाषायां रचितं साहित्यं सर्वमपि सततम् अस्मान् सर्वान् प्रेरयति। वयं वदामः भवन्तः वदन्ति अस्मादृशाः सर्वेपि संस्कृतानुरागिणः संस्कृतप्रेमिणः जनाः वदन्ति संस्कृत भाषा सरला भाषा संस्कृत भाषा मधुरा भाषा संस्कृत भाषा अमृत भाषा। इयं भाषा कठिना भाषा नास्ति। सर्वे संस्कृत भाषायां लिखितं ज्ञानं विज्ञानं पठितुं शक्नुवन्ति अवगन्तुं शक्नुवन्ति किन्तु लोके जनानां धारणा अस्ति संस्कृत भाषा अतीव कठिना भाषा। तर्हि इदानीं जीवनशैली कार्यक्रमस्य माध्यमेन तेषां जनानां एतां धारणाम् अपाकर्तुं केचन उपायाः सन्ति वा? यदि सन्ति चेत् तान् उपायान् कृपया अस्माकं श्रोतॄणां दर्शकानां च ज्ञानाय। अतीव उत्तमः रमणीयस्य प्रश्नोऽयं वर्तते। वर्तमाने भवता यदुक्तं यत् जनानां मध्ये एषा भ्रान्तिः वर्तते यत् संस्कृत भाषा कठिना तद् सा भ्रान्ति अपाकरणीया भवच्छदृशैः जनैः ग्रामं गत्वा एतादृशैः कार्यक्रमैश्च यतो हि संस्कृत भाषा सदृशी भाषा सरला अन्या नास्ति। सत्यं। कथं तो संस्कृत भाषा कठिना वर्तते इति के वदन्ति मन्ये ये संस्कृतस्य विरोधिनः सन्ति। कथं तो यदि ते तथा न वदिष्यन्ति तर्हि तस्य या स्वकीया भाषा वर्तते तस्याः प्रचारो न भविष्यति। एवं प्रायः जानन्ति भवन्तः सर्वासां भाषाणां रूपद्वयं भवति। सत्यं। सरल भाषा कठिना भाषा व्यावहारिकं रूपं साहित्यिकं रूपं च उभयोर्मध्ये अन्तरं तु अस्ति एव। सत्यं। ग्रामे गृहे किमपि अन्यत् वदामि यदा लेखनं करोमि तदा अन्यत् किमपि करोमि। तो संस्कृत भाषायाः अपि रूपद्वयम् अस्ति सामान्यतया। पठतु नाम
संस्कृत भाषा कुत्र कठिना वर्तते इति अहम ज्ञातुं न पारयामि। जतो हि एतादृशी सरला भाषा द्वितीया नास्ति। या रे बालक चल केन जानन्ति, रे बालक चल हिंदी सदृशमेव शुद्ध संस्कृतमस्ति। रे बालक चल आदि शंकराचार्यस्य जा लेखनी तस्मात् अधिकं कश्चिदपि इदानीं प्रतिष्ठानः नास्ति। सत्यं। तस्य महोदयस्य लेखनीं पश्यतु नाम भीष्म जननी हे मुनिवर कन्ये त्रिभुवन तारिणी पातक धन्ये। कुत्र काठिन्यम? नास्ति काठिन्यम। नास्ति। परंतु यदि आचार्य दंडिनम आचार्य बाणभट्टम पठिष्यन्ति भवन्तः तत्र वीर भटपटलो तरंग तुरंग कुंजर मुकर भीषण सकल रिपुगल कटक मथन मंदरायमान समुद्दंड भुजदंड गंधर्प कंदर्प सौंदर्य सौंदर्य इत्यादि परिपाटी वर्तते। एतत् साहित्यिकं रूपं, साहित्यिकं रूपम् अस्ति, शास्त्रीयं रूपम् इति शास्त्रीयं रूपं। यदि बालकानां पुरतः दण्डी महोदयस्य पद्यं गद्यं कश्चित् उपस्थापयति तस्य कृते कठिनं भविष्यत्येव। परंतु यदि बालकानां कृते बालकवत् संस्कृत भाषा स्यात् तर्हि हिंदी भाषां ये जानन्ति ते संस्कृतं ज्ञातुं पारयन्ति, ते संस्कृतं जानन्ति। यथा मया कदाचित् पूर्वं लिखितम् आसीत्, रे रे बालक चल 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 गंगायाः पारे चल उत्तरे केदारे चल। अत्र किन्नाम काठिन्यमस्ति? नास्ति काठिन्यं, कुत्रापि नास्ति। तो सरला तो अस्ति एव। लेखनेपि अहम गृहं गच्छामि इति संस्कृत में मैं विद्यालय अहम गृहं गच्छामि, मैं घर जाता हूँ। अस्य रूपं जेन केनापि प्रकारेण लिखन्तु भवन्तः। गच्छामि अहम गृहं गच्छामि, अहम गच्छामि गृहं, सर्वेषाम् एक एव अर्थः, एक एव अर्थः, सर्वमपि शुद्धं, सर्वमपि शुद्धं। अन्या काचित् यदि भाषा भवेत् कि यत्र वर्णानां पदानां परिवर्तनेनापि तदेव अर्थः स्यात् तर्हि मन्ये सौलभ्यं स्यात्। नास्ति, न, एवं न शक्यते। एम आई आंग्ल भाषायां आई एम एम आई केवलं यदि एतद् भवेत् तो अर्थ परिवर्तनं जायते, अनर्थः भवति। परंतु संस्कृत भाषायां पूर्णवाक्यं यथा कथंचित् करोति भवान् क्रियापूर्वं भवेत्, कर्तापूर्वं भवेत्, अन्यत् यत् किमपि पदं स्यात् तत् जत्र कुत्र स्थापयितुं शक्नोति भवान्। अतएव श्लोक निर्माणे अन्वयस्य जा परिपाटी वर्तते तदेव वर्तते। यथा आवश्यकता भवति, यथा आवश्यकता वर्तते तथा अन्वयं करोतु, अन्यथा सर्वं शुद्धमस्ति। सर्वं शुद्धम् अस्तु। बहु उत्तमतया संस्कृत भाषायाः वैशिष्ट्यं तत्र भवद्भिः प्रतिपादितम्। इदानीम् एकम् इतोपि संस्कृत भाषायाः व्याकरणम् अथवा महर्षि पाणिनिः, यदि वयं संस्कृतस्य चर्चां कुर्मः तो तत्र वेदाः, पुराणानि, उपनिषदः, वेदांगानि, दर्शनानि, रामायणम् अस्माकम् आदिकाव्यमेव अस्ति। तो तथैव पाणिनिव्याकरणं पाणिनेः नाम नूनम् आयाति एव। अस्माकं संस्कृतभाषायाः इदम् अपरं वैशिष्ट्यं यद् अत्र तु उच्चारणं कथं करणीयम् इति उच्चारणस्थानानि अपि तत्र पाणिनिना अथवा अस्माकं वैयाकरणैः, महर्षिभिः, ऋषिभिः, मुनिभिः अत्र विनिर्दिष्टानि सन्ति। यथा अकुह विसर्जनीयानां कण्ठः, तो उच्चारणस्थानम् अथ च द्विवचनम् अपि यदा वयं हिंदी भाषायाः चर्चां कुर्मः अथवा अन्या या कापि भाषा भवेत् तो एतद् अपि संस्कृतभाषायाः वैशिष्ट्यं प्रतिपादयति। तो अस्मिन् विषये अपि अस्माकं ये जीवनशैली कार्यक्रमस्य श्रोतारः सन्ति तान् किञ्चित् समासेन भवन्तः उपदिशन्तु इति निवेदनम्। अनेनैव प्रश्नेन मन्ये पूर्वतनीयानां प्रश्नानामपि व्याख्यानं भवितुमर्हति। आम्, कि व्याकरणं सर्वासां भाषाणां वर्तते। व्याकरण नियंत्रित भाषा एव प्रवर्तिता भवति। परंतु महर्षि पाणिनि प्रणीतं यद् व्याकरणं
तत् सर्वश्रेष्ठ इति आमनन्ति न केवलं भारतीयाः अपितु विश्वस्य सर्वे ये विद्वांसः सन्ति ते स्वीकुर्वन्ति यत् पाणिनीय महोदय विनिर्मितं यद् व्याकरणं तत् सर्वश्रेष्ठमस्ति। कथं? तन्निर्मित व्याकरणेन यः परामर्शितः शब्दः स शब्दः कदापि उच्चारण भेदादपि भेदं नाप्नोति समय प्रभावात्। समीचीनं। यथा आंग्ल भाषा भवेत्, हिंदी भाषा भवेत्, उर्दू भाषा भवेत् वा कालांतरे तस्य रूप परिवर्तनं दृश्यते। उर्दू भाषायामपि आंग्ल भाषायामपि रूप परिवर्तनं भवति। यथा अद्य हिंदी भाषामें वयं पश्यामः, हिंदी भाषायां पश्यन्तु भवन्तः रूप परिवर्तनं जातम् अस्ति। 100 वर्षपूर्वं यथा आसीत् तथा इदानीं नास्ति। परन्तु आदिकवि वाल्मीकि महोदयैः आदिकवि वाल्मीकिना यद् रामायणं विरचितं तस्मिन् काले लवकुशाभ्यां जेनोच्चारणेन तस्य पाठः कृतः तेनैव उच्चारणेन इदानीमपि पाठो भवति इति दृढ़ता, निश्चलता, स्थिरता इति संस्कृत भाषायाः वैशिष्ट्यम्। अथ च तस्य व्याकरणस्य महत्त्वं प्रतिपादयति। यद्यपि भाषा द्विधा वर्तते, वैदिकी भाषा लौकिक भाषा, तो लौकिक भाषायाः नियन्त्रणार्थं वैदिक भाषायाः शब्दमपि साधयितुं पाणिनीय महोदयैः कृतं यद् व्याकरणं तत् अन्ये ये वैयाकरणाः समागतवन्तः तैः व्याख्यातं यद् व्याकरणं तत् परं सुललितम् अस्ति। अथ च पूर्वं मया उक्तं भवतः प्रश्नः आसीत् यत् संस्कृत भाषा संस्कारस्य भाषा आसीत्, तो व्याकरणं पश्यतु नाम कि अत्र सर्वप्रथमं प्रथमपुरुषे कर्तुः गणना भवति, तो प्रथमपुरुषे सः तौ ते, मध्यमपुरुषे त्वं युवां यूयम्, अन्यपुरुषे उत्तमपुरुषे अहम् आवां वयम्। तो सः कः, तो जः कश्चित्, यः कश्चित्, तो अस्माकं संस्कारम् उत्पादयति यत् जीवने गृहातिरिक्तं कश्चित् अतिथि वर्तते, तृतीयो जनः वर्तते, तस्य स्थानं प्रथमं सः प्रमुखः। सः प्रमुखः। अहो जः परिचितः त्वम् अहम् इति तस्मात् अधः। अहं तु सर्वान्ते, अहं सर्वान्ते। तब जः जत्र अहं पदस्य सर्वान्ते गणना भवति, अपरिचितस्य सर्वप्रथमं गणना भवति। अर्थात परोपकारस्य प्रसिद्धिं पश्यन्तु भवन्तः कि जब अहं न जानामि तेन सत्य आवश्यकता वर्तते तदर्थं, तो सर्वप्रथमं तस्य आवश्यकतायाः पूर्तिर्भवेत्, तदनन्तरं स्वकीयस्य। तो परोपकारः पुण्याय पापाय परपीडनम् इति पश्यन्तु। अत्र अहं पदेन वयं वा अस्माकं भाषा अहं पदेन अहंकारस्य बोधं जानाति। अतएव ये आचार्याः अस्माकं सन्ति ते मङ्गलाचरणेऽपि बहुवचनस्य प्रयोगं कुर्वन्ति, न तु अहं पदस्य। उत्तमं। तेन ब्रूमः सहृदय मनः प्रीतये तत्स्वरूपम्, वन्यालोके आनन्दवर्धनाचार्यः कि तेन ब्रूमः न तु ब्रूवे। तो अहं पदस्य एतादृशं वैशिष्ट्यं न केवलं श्लोके। अत्र व्याकरण विषये मम प्रश्नः आसीत्। तु सामान्यः एवं कथन्ति यत् संस्कृतभाषायाः पठनं ज्ञानं विज्ञानं तत्र व्याकरणं कठिनम् इति जनानां धारणा, यथा आदौ अपि तत्र प्रश्नः आसीत्। तो अत्र अपरः प्रश्नः अस्ति, भाषायाः कृते व्याकरणस्य आवश्यकता अनिवार्या वा? यः भाषां पठितुम् इच्छति ज्ञातुम् इच्छति सः आदौ व्याकरणं पठेत्, एतत् आवश्यकं वा, अथवा व्याकरणं विना अपि भाषाज्ञानं भवितुम् अर्हति? भद्रं पूर्वं यथा उक्तं यद् भाषा द्विविधा वर्तते। एका भाषा तो वर्तते यद् गृहे वदामि बोलचाल भाषा, एका भवति लेखनस्य भाषा। तो सामान्यतया यदा अहं बालकं पाठयामि तदा तु न्यूनातिन्यूनं यदहं वदिष्यामि
तत्र सामान्य व्याकरणम् अस्ति एव, यत् अयि बालक चल सम्बोधनम् अस्ति, परन्तु यथा यथा भाषायां विलासो भवति तथा तथा व्याकरणस्यापि आवश्यकता वर्तते। कि यदि पाणिनीय व्याकरणेन नियन्त्रितं पदं प्रयुक्तं न स्यात् तर्हि अर्थस्य अनर्थं भवितुमर्हति। यथा रामः व्याघ्रं हन्ति, अस्य अर्थः राम बाघ को मारता है, परंतु राम पदे जह विसर्गः व्याघ्र पदे जत अनुस्वारः उभयोः विनिमयः यदि स्यात्, विसर्गः गच्छेत् व्याघ्रम् अनुस्वारः आगच्छेत् रामम्, तर्हि किं भविष्यति? अर्थ परिवर्तनम्। व्याघ्रः रामम् हन्ति। सत्यम। तो पहले राम बाघ को मार रहा था, अब बाघ राम को मारेगा। इत्युक्ते ये संस्कृतं पठितुम् इच्छन्ति, ये संस्कृतं ज्ञातुम् इच्छन्ति, ते पठेयुः। व्याकरणस्य चिन्ता न करणीया इति मम भावः। आरम्भे अनन्तरं गच्छता कालेन यथा छन्दोबद्धं पदं पद्यं है न, वृत्तगन्धोजितं गद्यम्, एवं प्रकारेण अनन्तरं व्याकरणस्य छन्दसाम् अलङ्काराणाम् अध्ययनं कुर्यात्। परन्तु भवति तत्र किं कि यदि व्याकरणस्य यद् मूलाधारः भूमिकारूपेण, यदि व्याकरणस्य आधारः दीयते शिष्येभ्यः पूर्वं, यतो हि बाल्यकालः भवति अभ्यासकालः, युवावस्थायाम् अभ्यासः न भवति, तो बाल्ये अभ्यासकालः वर्तते। तो यदि तदा अभ्यस्तः भवति तो स एव अभ्यासः अग्रे गत्वा प्रस्फुटति, पुष्परूपेण विकसति, तो स वैयाकरणः भवति, विद्वान् भवति। परन्तु युवावस्थायां यदि अभ्यासं करिष्यति व्याकरणशास्त्रस्य तो तथा विद्वान् तन्न भवितुमर्हति। अस्तु, बहु उत्तमतया भवद्भिः प्रतिपादितम्। एकं पद्यम् अकस्मात् अहं स्मरामि। यावत् स्थास्यन्ति गिरयः यावत् चन्द्रदिवाकरौ यावत् गंगा च गोदा च तावत् स्थास्यति संस्कृतम्। अपि च अयं निजः परो वेति गणना लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम्। किंच यत्र विश्वं भवत्येकनीडम् अस्माकं वेदमन्त्रेषु तत्र वर्णितमस्ति मित्रस्य चक्षुषा समीक्षामहे। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। मान्याः, संस्कृत भाषायाः वैशिष्ट्यम् एव इयं भाषा अस्माकं जीवनस्य मूल्यानां भाषा, नैतिकमूल्यानां भाषा, आध्यात्मिकमूल्यानां भाषा। अतः संस्कृत भाषां विना वयम् अस्माकं जीवनस्य कल्पनां कर्तुं न शक्नुमः। इदानीं 16 संस्काराः, तत्र केषुचित् ग्रन्थेषु अधिक संख्याकानां संस्काराणाम् अपि चर्चा अस्ति, परन्तु इदानीं वयं पश्यामः अस्माकं जीवने बालकस्य जन्मनः प्राग् एव संस्काराणाम् आरम्भः भवति। मनुष्यस्य जन्म से लेकर के मृत्यु पर्यंत सभी संस्कार संस्कृत भाषा में, संस्कृत भाषा के माध्यम से। अतः वयं वक्तुं शक्नुमः न केवलम् इयं देववाणी सुरभाषा अमृतवाणी, इयम् अस्माकं भारतीयानाम् इदानीं तु लोके सर्वत्र अस्माकं भाषायाः प्रचारः दृश्यते। अतः संस्कृत भाषा संस्काराणां भाषा अस्ति। तो इदानीं मान्याः निवेदनमस्ति, संस्कृत भाषा संस्काराणां भाषा अस्ति, तो अतः कथं संस्कृत भाषा अस्माकं सर्वेषामपि जीवनं प्रभावयति? भवति किं संस्काराणां या भाषा उत त संस्कारस्य 16 भेदाः सन्ति, 16 संस्काराः भवन्ति। तेषां चर्चा कुत्र वर्तते? संस्कृतशास्त्रे। यतो हि इयं भाषा प्राचीनकालात् सर्वप्राचीना भाषा वर्तते। तस्मिन् या तस्यां भाषायां 16 संस्कारस्य चर्चा वर्तते। मन्त्राः संस्कृत भाषायां विद्यन्ते। इदानीं यदि कश्चित् संस्कृत भाषामपहाय अन्य भाषया संस्कारं कर्तुं चिन्तयेदपि तदापि सफलः न स्यात्। सत्यं। कथं? तो जनानां विश्वासः तत्र नास्ति कि जनानां कस्याञ्चित् भाषायां प्रीतिः एकस्मिन् दिवसे न भवति। सत्यं। चिरकालानन्तरं भवति।
प्रीतिः तदैव जायते यदा जः विषयः तस्य हृदयं प्रभावयति तदा तस्य तस्यां भाषायां प्रीतिर्जायते। तो इदानीं पश्यन्तु नाम कि संस्कृत भाषायां मंत्राः लिखिताः सन्ति। कश्चिदपि संस्कारो भवेत्, विवाह संस्कारः, उपनयन संस्कारः, यत्किञ्चित् नामकरण संस्कारः, तत्र यदा कश्चिदागत्य मंत्रं पठति संस्कृत भाषा, तदैव जनाः जानन्ति यत् संस्कारः अभवत्, अन्यथा न। अंग्रेजी भाषायां यदि तस्य अनुवादो भवेत् कश्चिदागत्य पठेत् तर्हि किं जनाः किं वदिष्यन्ति, क्या हो गया पता नहीं, हाँ क्या हो गया पता क्या हो गया तो पता नहीं। इदानीम् आङ्ग्लभाषायाः तत्र भवद्भिः चर्चा कृता, स्मरणम् आगतं। लोके आङ्ग्लभाषायाः ज्ञाता, आङ्ग्लभाषायाः विद्वान्, तस्य एव सम्माननं भवति इति भावः अस्ति इति काचित् धारणा। तो अत्र कथं भवन्तः चिन्तयन्ति? भद्रनाम आङ्ग्लभाषायाः या स्थितिः इदानीं वर्तते तत्तु जानन्ति भवन्तः यत् अस्माकं यदा पराधीनाः आसन् तदा चर्चा वर्तते। तस्य प्रचारस्य कृते आङ्ग्लभाषायाः प्रचारस्य कृते बहु प्रयासः विहितः, संस्कृतभाषायाः ह्रासाय, अंग्रेजीभाषायाः प्रचाराय। अतएव अस्माकं समाजे न जाने चिरकालानन्तरम् एषः प्रभावः सञ्जातः यत् वयं जानीमः वा व्यवहारे दर्शयामः, ओहो हो अंग्रेजी पढ़ा हुआ आदमी है, बड़ा विद्वान है। परन्तु एतादृशी स्थितिः नास्ति। सत्य घटनां वदामि, एकस्मिन् रेलयाने संस्कृत भाषया वार्तालापं कुर्वन्तः आसं वयम्। अन्ये ये जनाः आसन् संस्कृतं न जानन्ति स्म, संस्कृतं श्रुत्वा ते तथा स्वागतं कृतवन्तः यद् वयमपि आश्चर्यचकिताः सञ्जाताः। ते वदन्ति यत् भवन्तः यद् किं वदन्ति इति अहं न जानामि, परन्तु तेषां श्रद्धा, संस्कृतं श्रुत्वा जनानां श्रद्धा, विश्वासः, निष्ठा, समर्पणं संस्कृतं प्रति अस्ति इति तत्र भवद्भिः प्रतिपादितं। तत्र 18 पुराणेषु व्यासस्य वचनद्वयं परोपकारः पुण्याय पापाय परपीडनम् इति यथा अस्माभिः पूर्वमपि चर्चा कृता। किंच यदि हास्ति तदन्यत्र यन्ने हास्ति न तत्क्वचित्, जो यहाँ है वही अन्य जगह है, जो यहाँ नहीं है, संस्कृत में नहीं है, वो कहीं नहीं है इति भावः। संस्कृत भाषा वस्तुतः एषा अमरवाणी अस्ति, अमृत भाषा अस्ति, सरला भाषा अस्ति। संस्कृत भाषाम् अद्य लोके सर्वे पठन्तु। भवन्तः अस्माकं प्रार्थनां निवेदनम् अंगीकृत्य अत्र आगताः। अस्माकं जीवनशैली कार्यक्रमे भवद्भिः अस्माकं श्रोतॄणां कृते तत्र ज्ञानं प्रदत्तम्, अतः वयं दूरदर्शन पक्षतः भवतां हार्दिकं धन्यवादं ज्ञापयामः, कार्तज्ञम् अहम् आविष्करोमि। एतादृशम् एव पुनः कमपि नवीनं विषय आदाय कदाचित् पुनः भवतां सम्मुखे वयम् उपस्थिताः भविष्यामः। संस्कृतभाषायाः अध्ययनाय, पठनाय भवन्तः सर्वेपि तत्र रुचिं प्रकटयन्तु इति निवेदनं। संस्कृतभाषा अतीव सरला भाषा अस्ति। संस्कृतभाषा अस्माकं संस्काराणां भाषा अस्ति। संस्कृतभाषां विना भारतीयसंस्कृतेः या भारतीया संस्कृतिः लोके विस्तृता अस्ति, प्रसिद्धा अस्ति, तस्याः कल्पना कर्तुं न शक्यते इत्येव भवतां तत्र भवत्सु निवेदनं कृत्वा अहम् इदानीम् अत्रैव विरमामि। भवेत् तावत् शुभं मंगलं। नमो नमः। जयतु संस्कृतं, जयतु भारतम्।